ॐ नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। श्रीसत्यनारायणव्रतकथायां प्रथमोऽध्यायः। व्यास उवाच। एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु। ऋषयः ऊचुः व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलम्। तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। सूत उवाच। नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरर्षये यथैवाह तच्छृणुध्वं समाहिताः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः। ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः। केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति सञ्चिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदापद्म वनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नारद उवाच। नमो वाङ्मनसातीत रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत। श्रीभगवानुवाच। किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारद उवाच। मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथं शमयेन्नाथ लघुपायेन तद्वद। श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवानुवाच। साधु पृष्टं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मर्ते च दुर्लभम् तव स्नेहान्मया विप्र प्रकाशः क्रियते धुना। सत्यनारायणस्यैव व्रतं सम्यग् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं नारदो मुनिरब्रवीत्। नारद उवाच। किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं व्रतं प्रभो। श्रीभगवानुवाच। दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदम्। यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धा समन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे तोरणादि च कर्तव्यं कदलीस्तम्भमण्डितम्।
पञ्चभिः कलशैर्युक्तं ध्वजाद्यैश्च समन्वितं जलपूर्णं सरत्ने च पूगे फलसमन्विते भूषिते पुष्पमालाभिः सप्तधान्योपरिस्थिते छादयेत् पट्टवस्त्रैर्नानावस्त्रविचित्रितैः चन्दनादिसुगन्धेन लेपयेद् गृहमण्डपं शङ्खभेरी मृदङ्गं च वादयेत् बहुभिर्जनैः नानामङ्गलचारैस्तु कर्तव्यं निजसज्जनैः सन्ध्यायां नियमं कृत्वा दन्तधावनपूर्वकम् प्रातरुत्थाय मेधावी स्नात्वा श्यकमाचरेत् तदनु प्रतिमामेकां सुवर्णस्य शुभाकृतिं कारयेद्वित्तमानेन स्थापयेच्च यथाविधि पञ्चामृतैस्ततो वस्त्रयुग्मेन परिवेष्टितां ताम्रपात्रेषु विन्यस्य स्थापयेत् प्रतिमां शुभां प्रतिष्ठां च प्रकुर्वीत स्वस्तिवाचनपूर्वकं चन्दनेन सुगन्धेन पुष्पैः कालोद्भवैः फलैः धूपदीपैश्च नैवेद्यैस्ताम्बूलैः सफलैः शुभैः ब्राह्मणैर्बान्धवैश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमम् रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा सपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्राश्च प्रतिभुजयेत् प्रसादं भक्षयेद् भक्त्या नृत्यगीतादिकं चरेत् ततश्च स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेत् ध्रुवम् विशेषतः कलियुगे लघुपायोऽस्ति भूतले। ॐ जय जय श्री स्कन्दपुराणे चतुर्विंशतिसहस्रसंहितात्मके अन्यदेवरेवाखण्डे सत्यनारायणव्रतकथायां प्रथमोपारायणः भगवते नारायणार्पणमस्तु।